कति वेद अंगानि सन्ति? कति वेद अंगानि सन्ति? तर्हि षट् वेद अंगानि सन्ति। 6 वेदस्य अंगानि सन्ति। अनन्तरं प्रश्नः आगच्छति, मंत्रो ब्राह्मणयो वेद नामधेयं कस्य इयम् उक्तिः? मंत्रो ब्राह्मणयो वेद नामधेयं कस्य इयम् उक्ति? तर्हि आचार्यसायणस्य उक्तिः अस्ति, मंत्रो ब्राह्मणयो वेद नामधेयं। तथैव प्रश्नः अस्ति, साबरभाष्यानुसारेण ब्राह्मणग्रन्थानां प्रतिपाद्यविषयाः कति विधाः? 79 प्रश्नः अस्ति, पश्यन्तु। साबरभाष्यानुसारेण ब्राह्मणग्रन्थानां प्रतिपाद्यविषयाः कति विधयोः? तर्हि 200 विधयोः। अग्रे प्रश्नः अस्ति, ऐतरेयब्राह्मणे कति अध्यायाः सन्ति? ऐतरेयब्राह्मणे कति अध्यायाः विद्यन्ते? तर्हि 40। 81 प्रश्नः अस्ति, चोरैवेति इति वाक्यांशेन सम्बन्धग्रन्थः कः? चोरैवेति इति वाक्यांशेन सम्बन्धग्रन्थः अस्ति ऐतरेयब्राह्मण। कौशितकी ब्राह्मणे कति अध्यायाः सन्ति? कौशितकी ब्राह्मणे 30 अध्यायाः सन्ति। 83 प्रश्नः अस्ति, पश्यन्तु। राजसूयो यागः शतपथब्राह्मणस्य कस्मिन् काण्डे उपलभ्यते? राजसूययज्ञः शतपथब्राह्मणस्य कस्मिन् काण्डे उपलभ्यते? तर्हि पञ्चमकाण्डे, शतपथब्राह्मणस्य पञ्चमकाण्डे राजसूययागः उपलभ्यते। अनन्तरं 84 प्रश्नः, ताण्ड्यमहाब्राह्मणस्य प्रमुखप्रतिपाद्यविषयः कः? ताण्ड्यमहाब्राह्मणस्य प्रमुखप्रतिपाद्यविषयः कः? सामः सामयागश्च। सामः सामयागश्च ताण्ड्यब्राह्मणस्य मुख्यः प्रतिपाद्यविषयः। अनन्तरं प्रश्नः 85 अस्ति, वश्चमेधातिथे आख्यायिका कस्मिन् ब्राह्मणे समुपवर्णितः अस्ति? वश्चमेधातिथे आख्यायिका कस्मिन् ब्राह्मणे समुपवर्णितः अस्ति? ताण्ड्यमहाब्राह्मणे। ताण्ड्यमहाब्राह्मणे वश्चमेधातिथे आख्यायिका कस्मिन् ब्राह्मणे समुपलभ्यते? ताण्ड्यमहाब्राह्मणे। 86 प्रश्न, षड्विंश ब्राह्मणे कति प्रपाठकाः सन्ति? षड्विंश ब्राह्मणे कति प्रपाठकाः सन्ति? तर्हि 5 प्रपाठकाः सन्ति षड्विंश ब्राह्मणे। 87 प्रश्नः अस्ति, सामविधान ब्राह्मणे कति प्रकरणानि सन्ति? सामविधान ब्राह्मणे कति प्रकरणानि सन्ति? तर्हि 3 प्रकरणानि सन्ति सामविधान ब्राह्मणे। अनन्तरं 88 प्रश्नः अस्ति, आर्षेय ब्राह्मणे कति प्रपाठकाः सन्ति? आर्षेय ब्राह्मणे कति प्रपाठकाः सन्ति? तर्हि 3 प्रपाठकाः सन्ति आर्षेय ब्राह्मणे। पश्यन्तु, गौपथ ब्राह्मणस्य विभागसंख्या अस्ति डैश। 89 प्रश्नः, गौपथ ब्राह्मणस्य विभागसंख्या अस्ति 2 अस्ति, पूर्वगपथ उत्तरगपथश्च। प्रश्न 90, सम्पूर्णगौपथ ब्राह्मणे कति प्रपाठकाः सन्ति? सम्पूर्णगौपथ ब्राह्मणे प्रपाठकाः 11 सन्ति। अनन्तरं 91 प्रश्नः, अरण्य अध्ययनात् आरण्यकम् इति कस्यम् उक्ति? अरण्य अध्ययनात् एतद् आरण्यकम् इति
आचार्यसायणस्य उक्तिरस्ति। अनन्तरं प्रश्न 92 सर्वरुच सर्ववेदाः सर्वे घोष एकैव व्यापृतः प्राण एव प्राण इत्यनेन वाक्येन सम्बन्धारण्यकग्रन्थः कः? सर्वरुचः सर्वे वेदाः सर्वघोष एकैव व्यापृतः प्राण एव प्राणः इत्यनेन वाक्येन सह सम्बन्ध आरण्यकग्रन्थः अस्ति ऐतरेय आरण्यक। अनन्तरं प्रश्नः अस्ति 93 कश्यप पश्यक भवति कश्यपः पश्यक भवति इति सर्वं पश्यति इति सूक्ष्मात् वाक्यमिदं केन आरण्यकेन सम्बन्धः अस्ति? कश्यप पश्यक भवति यत् सर्वं पश्यति इति सूक्ष्मात् वाक्यमिदम् अस्ति तैत्तिरीय आरण्यकस्य। 94 प्रश्नः अस्ति तवलकार आरण्यके कति अध्यायाः सन्ति? तवलकार आरण्यके अध्यायाः सन्ति 4। अथ अर्ध वा एष आत्मन यत् पत्नी वाक्यमिदं केन आरण्यकेन सह सम्बन्धः अस्ति? अथ ऊर्ध वा एष आत्मनः यत् पत्नी वाक्यमिदं केन आरण्यकेन सह सम्बन्धः अस्ति? तर्हि तैत्तिरीय आरण्यकेन सह सम्बन्धः अस्ति। 96 प्रश्नः अस्ति नचिकेतसः पित्रा कृतः यागविशेषः कः? नचिकेतसः पित्रा कृतः यागविशेषः अस्ति विश्वजितयागः। पवमानसूक्तस्य देवता कः? पवमानसूक्तस्य देवता सोमः। 98 वैदिककालनिर्णये ज्योतिषशास्त्रस्य उपयोगः केन कृतः? वैदिककालनिर्णये ज्योतिषशास्त्रस्य उपयोगः आचार्य तैलकेन कृतः। जलास इति कस्य विशेषणमस्ति? रुद्रस्य विशेषणमस्ति। को नाम देवद्युस्तनया सूर्यः हरिश्चन्द्र उपाख्यान कस्मिन् ब्राह्मणे उपलभ्यते? हरिश्चन्द्र उपाख्यान ऐतरेय ब्राह्मणे उपलभ्यते। 102 प्रश्न ब्राह्मणग्रन्थेषु किं निरूपितः भवति? ब्राह्मणग्रन्थेषु किं निरूपितः भवति? यज्ञानुष्ठानस्य पद्धत्याः सह फलप्राप्तिः तद्विधे निरूपणश्च। वेदानां कौ द्वौ भेदौ संहिता ब्राह्मणश्च। द्वौ भेदाः अस्ति वेदानां संहिता ब्राह्मणा च। वेद हि मन्त्रब्राह्मण भेदेन द्विविधः। वेद हि मन्त्रब्राह्मण भेदेन द्विविधः अस्ति। संहिता का कथ्यते? 104 संहिता का कथ्यते? संहिता वेदमन्त्रभागं संहिता कथ्यते। 105 आरण्यक ब्राह्मणयोर्मध्ये क भेदः? आरण्यक ब्राह्मणयोर्मध्ये क भेदः? आरण्यके संहितापरक विवेचनम् अस्ति। आरण्यके संहितापरकं विवेचनम् अस्ति तथा ब्राह्मणे संहितापरकं भाष्य उपलभ्यते। 106 प्रश्न ब्राह्मणग्रन्थानां कियती संख्या अस्ति? ब्राह्मणग्रन्थानां संख्या 13 एव। 107 वेदत्रयी इत्यस्य संहिता कस्य घटकस्य प्रतीकः भवति? वेदत्रयी इत्यस्य संहिता कस्य घटकस्य प्रतीकः भवति? ऋग्वेदस्य शरीरं, यजुर्वेदस्य मनः, सामवेदस्य बुद्धिः। वेदत्रयी इत्यस्य संहितायाः कस्य घटकस्य प्रतीकः भवति? ऋग्वेदस्य शरीरं, यजुर्वेदस्य मनः, सामवेदस्य बुद्धिः। 108 प्रश्नः अस्ति अथर्ववेद कस्य घटकस्य प्रतीकः अस्ति? अथर्ववेदः कस्य घटकस्य प्रतीकः वर्तते? आत्मायाः। संहिताचतुष्टयस्य संकलनकर्ता कः? संहिताचतुष्टय ऋक्संहिता, यजुसंहिता, साम अथर्वसंहिता। संहिताचतुष्टयस्य संकलनकर्ता अस्ति महर्षि वेदव्यास। रीतिज शब्दस्य का अर्थ? यज्ञकर्ता। वेदस्य के त्रय विभागा? संहिता, ब्राह्मण, आरण्यकम् इति वेदस्य त्रय विभागा। 112 उपनिषद इत्यस्य अपरनामः वेदान्त।
उपनिषद इत्यस्य अपरनाम वेदान्तः। प्रतिपादितः विषयस्य दृष्ट्या वेदस्य के विभागाः? प्रतिपादितविषयस्य दृष्ट्या वेदस्य के विभागाः? द्वौ एव, कर्मकाण्डं ज्ञानकाण्डंश्च। 114 महाभाष्यानुसारं वेदानां कियत्यः शाखाः सन्ति? महाभाष्यानुसारं वेदानां कियत्यः शाखाः सन्ति? ऋग्वेदस्य 21, यजुर्वेदस्य 100, सामवेदस्य 1000 तथैव अथर्ववेदस्य 9 शाखा। इपडान् अस्ति, नोट् कुर्वन्तु। ऋग्वेदस्य शाखा 21, यजुर्वेदस्य 100, सामवेदस्य 1000, अथर्ववेदस्य 9 शाखा। 115 यज्ञ साक्षात् कस्य रूपं भवति? यज्ञ साक्षात् विष्णुः रूपं भवति। 116 प्रश्नः अस्ति, मुक्तिक उपनिषद इति आधृत्य उपनिषदानां कियती संख्या? मुक्तिक उपनिषद इति आधृत्य उपनिषदानां कियती संख्या? 102 द्वि अधिकं 100। 117 प्रश्न, सूत्रग्रन्थः कति भागेषु विभक्त अस्ति? तर्हि सूत्रग्रन्थः 4 भागेषु विभक्तम् अस्ति एव। स्रोतसूत्र, गृहसूत्र, धर्मसूत्र, शुल्बसूत्रश्च। रेखागणित कुत्र प्राप्नोति? शुल्बसूत्रे। कः वेदविभाजकः? वेदव्यासः। गद्यात्मक वेदः कः? शुक्लयजुर्वेद गद्यात्मक वेदः। 121 प्रश्न, कः वेदः गद्यात्मक पद्यात्मकश्च? कृष्ण यजुर्वेद, कृष्ण यजुर्वेद उभयः गद्यपद्यमय एव। 122 प्रश्न, यज्ञानुष्ठानेन सम्बन्धभेदः कः? यज्ञानुष्ठानेन सह सम्बन्धः अस्ति यजुर्वेदस्य। 123 प्रश्न, मंत्रो ब्राह्मणयोः कस्य अर्थः भवति? वेदस्य। 124 प्रश्न, कति वेदांगानि सन्ति? कति वेद अंगानि सन्ति? षड्वेद अंगानि। शिक्षा, कल्प, व्याकरण, निरुक्त, छन्द, ज्योतिषं च। 125 प्रश्न, वेदानां कानि महत्वानि? वेदज्ञानस्य प्राप्त्यर्थं वेदांग अध्ययनं विशिष्ट महत्वमस्ति। वेदज्ञानस्य प्राप्त्यर्थं वेदांग अध्ययनस्य विशिष्टं महत्वम् अस्ति। 126 प्रश्न, शिक्षा वेदांगस्य किम् उद्देश्यं? वैदिक ऋचाणाम् उच्चारणं विशेष उद्देश्यम्। 127 प्रश्न, शिक्षायाः का उपमा प्रदीयते? शिक्षा ग्रहणं तु वेदस्य पाणिनीय व्याकरणदृष्ट्या। 128 प्रश्न, ऋग्वेदेन सम्बन्ध शिक्षाग्रन्थाः के सन्ति? ऋग्वेदेन सह सम्बन्ध शिक्षाग्रन्थाः सन्ति शौनकीय शिक्षा, वासिष्ठ शिक्षा, पाणिनीय शिक्षाश्च। 129 प्रश्न, कस्य व्याकरणस्य शिक्षा सर्वैः वेदे सम्बन्धः मन्यते? पाणिनीय शिक्षा एव सर्वप्रसिद्धः अस्ति, जनादृतः अस्ति। 130 प्रश्न, शुक्लयजुर्वेदस्य कः शिक्षाग्रन्थः प्रसिद्धः? याज्ञवल्क्य शिक्षाग्रन्थः। 131 प्रश्न, कृष्णयजुर्वेदस्य कः शिक्षाग्रन्थः लभ्यते? भरद्वाज शिक्षा, संहिता शिक्षा, व्यास शिक्षाश्च। 132 प्रश्न, सामवेदस्य शिक्षाग्रन्थाः के सन्ति? सामवेदस्य शिक्षाग्रन्थाः के सन्ति? नारदीय शिक्षा, गौतमीय शिक्षा, लोम शिक्षा, एते शिक्षाग्रन्थाः सामवेदीयाः सन्ति। 133 प्रश्न, अथर्ववेदस्य शिक्षाग्रन्थः अस्ति माण्डूक्य शिक्षा। अथर्ववेदस्य शिक्षाग्रन्थः अस्ति माण्डूक्य शिक्षा। वर्तमानकाले कियन्ति प्रातिशाख्याः उपलभ्यन्ते? तर्हि 5 एव। ऋक्, तैत्तिरीय, वाजसनेयी, सामार्थव प्रातिशाख्यानि। ऋक्, तैत्तिरीय, वाजसनेयी, सामार्थव, साम अथर्व प्रातिशाख्यानि। 135 प्रश्न, वैदिक साहित्ये लौकिक शब्देन के गृह्यन्ते? पृथ्वी, अंतरिक्ष,
स्वर्गः पृथिवी अन्तरिक्ष सर्गः पशूनौ इत्यस्य सम्बन्धः केन स्थानेन वर्तते? द्युलोकेन सह जुगळदेवता का असीनौ जुगळदेवता अस्ति। मित्राणि, अद्य एतावत्पर्यन्तं भवतु। श्वः वयम् आलोचयामः अधिकं। तर्हि विरमामि। जयतु संस्कृतं, जयतु भारतं, वन्दे संस्कृतं मातरं। जय जगन्नाथ, जय माता।